सर्वेभ्यो नमो नमः। अत्र भवतां समेषां स्वागतं। बृहदारण्यकोपनिषदः याज्ञवल्क्य-मैत्रेयी-संवादस्य इत्यस्मिन् पाठे सर्वेषां स्वागतं। भवन्तः इतः पूर्वं बृहदारण्यकोपनिषदः पठितवन्तः। बृहदारण्यकोपनिषदि कति अध्यायाः इति ज्ञातवन्तः। मोक्षविषयेपि ज्ञातवन्तः। ब्रह्म प्राप्य अमरत्वं कथं प्राप्तुं शक्यम् इति ज्ञातवन्तः। अस्मिन् पाठे अस्माभिः मुख्यत्वेन अस्य पाठस्य अध्ययनेन भवन्तः याज्ञवल्क्य-मैत्रेयी-संवादविषये सम्यक्तया ज्ञास्यन्ति। आत्मतत्त्वविषये ज्ञास्यन्ति। आत्मैवेदं सर्वमिति ज्ञास्यन्ति। अत्र बृहदारण्यकोपनिषदि याज्ञवल्क्य-मैत्रेयी-संवादप्रकरणे भवतां सर्वेषां स्वागतं। बृहदारण्यकोपनिषत् परिमाणस्य तत्त्वज्ञानप्रतिपादनस्य दृष्ट्या बहुतरं विशालकायो ग्रन्थः अस्ति। अस्य कथा अस्ति यत् एकवारं ब्रह्मज्ञानी राजा जनकः एकां महतीं विद्वत्सभां योजयामास। तत्र देशविदेशस्य शतशः विद्वांसः समागताः आसन्। तेषु जनकस्य पुरोहितः याज्ञवल्क्यः ब्रह्मज्ञानसम्बद्धं शास्त्रार्थम् अकरोत्। अन्ते च सर्वान् परित्यज्य राजपुरस्कारं लब्धवान्। अस्यामेव सभायामेव याज्ञवल्क्यः मैत्रेयी ब्रह्मज्ञानम् उपदिशति। बृहदारण्यकोपनिषदीयं न केवलं तत्त्वज्ञानदृष्ट्या अतीव प्रामाणिका वर्तते, अपि तु आकारदृष्ट्यापि अतीव विशाला अस्ति। षडध्यायसमन्वितेऽस्मिन् उपनिषद्ग्रन्थे याज्ञवल्क्यस्य ब्रह्मविषयकं तत्त्वज्ञानम् अतीव विस्तरेण निरूपितमस्ति। प्रथमे अध्याये तु प्राणश्रेष्ठतायाः सृष्टिविषयकं वर्णितमस्ति। द्वितीयाध्याये काशीराजस्य अजातशत्रोः ब्रह्मविद्यायाः ज्ञानेन दृप्तस्य गार्ग्यस्य वर्णनम् अतीव रोचकम् अस्ति। तृतीयचतुर्थाध्यायोः जनक-याज्ञवल्क्योः संवादोऽस्ति। पञ्चमाध्याये विविधदार्शनिकविषयाणां विवेचनमस्ति। षष्ठाध्याये प्रवहन्-जैवलेः श्वेतकेतुः आरुणेयस्य च दार्शनिकसंवादः सङ्गृहीतोऽस्ति। अस्मिन् अध्याये प्रवहन्-जैवलिः पञ्चाग्निविद्यायाः विशदं विवेचनम् अकार्षीत्। अत्र महर्षि याज्ञवल्क्यः गृहस्थाश्रमात् सन्न्यासाश्रमं जिगमिषुः। मैत्रेयीम् उवाच, सपत्न्या कात्यायन्या तव वित्तं संभागं करिष्यामि। मैत्रेयी तु अमृतत्वार्थिनी मुमुक्षुणा पत्या सह चिरवासेन तत् परिचरणादि लब्धान्तःकरणशुद्ध्या सञ्जातः मुमुक्षाय अपृच्छत्, मैत्रेया वित्तसंभागेन लब्धेन वित्तेन अमृतः स्यामिति। तदा याज्ञवल्क्यः तु प्रत्युवाच, ताम् अमृतत्वस्य तु नाशास्ति वित्तेन इति। यथा एव उपकरणवताम् असनवसनादिवतां जीवितं तथैव भवत्यापि स्यात्। वित्तेन अमृतत्वस्य आशा नास्तीति। ज्ञानसाध्यत्वात् अमृतत्वस्य न तु कर्मसाध्यत्वं, किंच कर्मणां तत्त्वविज्ञानविरोधिनां तत्सहभावान् उपपत्तेः। ततो मैत्रेयी न वित्तेन प्रयोजनं। यदेव भगवान् अमृतत्वसाधनं वेद तदेव मे ब्रूहि। ततो याज्ञवल्क्य उवाच, एहि यास्सो प्रियभाषसे इति तां प्रशस्यत तमम् अमृतत्वसाधनम् आत्मज्ञानम् उपदिदेश। लोके पत्यादयो जायादीनां प्रिया भवन्ति, कस्मै प्रयोजनाय? विचारे क्रियमाणे न पत्यादीनां प्रयोजनाय प्रिया भवन्ति, अपि तु आत्मनः कामाय एव प्रिया भवन्ति। अतएव तेषु स्वाभिमतसम्पादकत्वं दशायामेव स्वानिष्टसम्पादकत्वदशायां न प्रीतिरस्ति। अतः तेषां प्रियत्वं सोपाधिकमेव। आत्मनस्तु निरुपाधिकं प्रियत्वं। तस्मात् अनात्मभ्यो वैराग्यं प्राप्य यत्र निरुपाधिकं प्रियत्वं तस्यैव आचार्य उपदेशम् अनुश्रवणात्
द्विद्वारा तस्यैव साक्षात्कार इति। ततो ब्रह्म तं परात् आद्यो अन्यत्रात्मनो ब्रह्मवेद इत्यादिना त्रल प्रत्ययः प्रथमार्थे आत्मा अन्यत्वेन दृष्टा ब्राह्मणत्व जाति अमृतत्व पदात् निराकर्तव्या, अर्थात सर्वस्यापि जगतः आत्मैव तत्त्वं रज्जुरिव सर्पस्य। अत्र अनेक दृष्टान्तोपादानं सामान्यबहुत व्यापनाय तदेव विशदयति। चिन्मात्रानुगमात् सर्वत्र चित् रूपतैव इत्याह दुन्दुभ्यादि दृष्टान्तैः यस्मिन् गृहीते तद् गृह्यते, यस्मिन् गृहीते न गृह्यते तत् तेषु अनुगतं भवतीति न्यायेन जगतो चिदात्ममात्रतत्त्वं निरूपयति श्रुतिः भगवती। एवं उत्पत्तिकालेपि प्रागुत्पत्तेः ब्रह्मैव इति ज्ञातुं शक्यमित्याह। एवं आर्द्रैर्धाग्नेः धूमविस्फुल्लिङ्गादयः विच्चरन्ति, तथैव महतो भूतस्य विच्चरत् नामरूपात्मकं जगत् तत्त्व अन्यत्वाभ्यां निरूपयितुं न शक्यते। एवं एकायन प्रक्रियायां प्रलयसमयेपि तस्मिन् च एवात्मनि जगतो अनुप्रवेशः, अतः आत्मैव जगत्, तस्मात् इदं सर्वम् अयमात्मेति निरूपयति श्रुतिः। एवं सर्वात्मतत्त्वादिना ब्रह्मणः सप्रपञ्चत्वेन विकारित्वे निष्प्रपञ्च ब्रह्म प्रतिपादक आगम विरोधे प्रसक्ते सप्रपञ्चत्वस्य आरोपितत्व प्रतिपादनार्थं स यथा सैन्धव घनो अनंतरो अवाह्यः कृत्स्नो रसघन एवं वा अरे अयमात्मा अनंतरो अवाह्यः कृत्स्नः प्रज्ञानघन एव इत्यादिना अभिधाय अन्ते स एष नेति। न इत्ययमात्मा अगृहो न हि गृह्यते इत्यादिना सर्वप्रपंच निषेधः। तस्मात् मैत्रेयी ब्राह्मण संदर्भे अध्यारोप अपवादाभ्यां जीवत्व ईश्वरत्व उपलक्षित शुद्ध चैतन्य रूप ब्रह्म स्वरूप मात्र प्रतिपादनम परम इति। तत्र आत्मज्ञानस्यंगभूतं संन्यासं विधातुं चतुर्थ ब्राह्मणम् आख्यायिकाम् एकां वदति। ब्रह्मयज्ञस्य याज्ञवल्क्यस्य मैत्रेयी कात्यायनीति द्वे पत्न्यौ आस्तां। प्रव्रजितुम् इच्छन् सः स्वसंपत्तिं पत्न्योः वितरणं चिकीर्षुः। ते आहूय अवदत्। मैत्रेयीति होवाच याज्ञवल्क्य उद्देश्यन्वा अरे अस्मात् स्थानास्मि हस्त तेनया कात्यायन्यान्तं करवाणीति। याज्ञवल्क्यो नाम ऋषिः स्वभार्याम् आमन्त्र्य किं कृतवान् इति तदाह उद्यास्यान्निति वै शब्दो अवधारणार्थः। आश्रमानन्तर यास्यन् इव अहम् अस्मीति सम्बद्धः। उक्त इच्छानन्तरं भार्यायाः कर्तव्यं दर्शयति। अतिथि सति भार्यादौ संन्यासस्य तद अनुज्ञापूर्वकत्व नियमादिति भावः। कर्तव्यानन्तरं कथयति आवयोः विच्छेदः स्वाभाविको अस्ति। पतिद्वारेण युवयोः मया सम्बध्यमानयोः यः सम्बन्धः आसीत् तस्य सम्बन्धस्य विच्छेदं करवाणि। द्रव्ये तु न स्त्री स्वातन्त्र्यम्, अतः वित्तेन संविभज्य इवां गमिष्यामि। तदा मैत्रेयी धनपूर्णया पृथिव्या अहममृता भवामि वा इत्यपृच्छत्। तदा याज्ञवल्क्यः धनसाध्यै अग्निहोत्रादिभिः कर्मभिः अमृतत्वं नैव लभ्यते इत्युवाच। सा होवाच मैत्रेयी यन्नुमा इयं भगोः सर्वा पृथिवी वित्तेन पूर्णा स्यात् कथं तेनामृता स्यामिति नेति। होवाच याज्ञवल्को यथो उपकरणवतां जीवति तदर्थवत् ते जीवितं स्यात् अमृतत्वस्य तु नाशातीति वित्तेनेति। मैत्रेयी मोक्षमेव अपेक्षमाणा भर्तारं प्रत्यानुकूल्यमात्मनो दर्शयति। सैव मुक्ता होवाच यद्यदि नु इति वितर्के मे ममेयं पृथिवीभागो भगवन् सर्वा सागर परिक्षिप्ता वित्तेन धनेन पूर्णा स्यात्। कथं न कथं शब्दस्य प्रश्नार्थत्वपक्षे वाक्यं योजयति। तेन पृथिवी पूर्णा वित्तसाध्येन कर्मणा अग्निहोत्रादिना अमृता स्यामिति। याज्ञवल्क्यः प्रत्युवाच यदि मंत्रस्थ कथं शब्दः अपेक्षार्थकः तदा न इति पदेन याज्ञवल्क्यः अनुमोदनं कृतं। यदि प्रश्नार्थकः
तदा प्रतिवचनार्थं नैव स्याम् अमृता किं तर्हि यथैव लोके उपकरणवतां साधनवतां जीवितं सुखोपभोगसम्पन्नं तथैव तद्वदेव तव जीवितं स्यात् अमृतत्वस्य तु नासा वित्तेन वित्तसाध्येन कर्मणेति तदासाधनं निराकृत्य आत्मतत्त्वसाधनम् उपदिशतु इति प्रार्थितवती। सा होवाच मैत्रेयी येनाहं नामृता स्याम् किमहं तेन कुर्यात् यदेव भगवान् वेद तदेव ब्रूहीति। सा होवाच मैत्रेयी एवमुक्ता प्रत्युवाच मैत्रेयी यद्देवं येनाहं नामृता स्याम् किमहं तेन वित्तेन कुर्यात् यद्देव भगवान् केवलम् अमृतत्वसाधनं वेद तदेवम् अमृतत्वसाधनं मह्यं ब्रूहि। ततो याज्ञवल्क्य उवाच एहि आसो प्रियभाषसे इति तां प्रशस्यतमम् अमृतत्वसाधनम् आत्मज्ञानम् उपदिदेश। स होवाच याज्ञवल्क्यः प्रिया बतारे नः सती प्रियं भासत एहि आसो व्याख्यास्याति ते व्याचक्षाणस्य तु मे निदिध्यास्वेति। स होवाच याज्ञवल्क्यः एवं वित्तसाध्ये अमृतत्वसाधने प्रत्याख्याते याज्ञवल्क्यः स्वाभिप्रायसम्पत्तौ तुष्ट आह। स होवाच प्रियेष्टा वतेत्य अनुकम्प्याः अरे मैत्रेयी नोऽस्माकं पूर्वमपि प्रिया सती भवन्तीदानीं प्रियमेव चित्तानुकूलं भाष्ये अत एहियासु उपविश व्याख्यास्यामि यत्ते तवेष्टम् अमृतत्वसाधनम् आत्मज्ञानं कथयिष्यामि व्याचक्षाणस्य तु मे मम व्याख्यानं कुर्वतो निदिध्यासस्व वाक्यान्यर्थतो निश्चयेन ध्यातुमिच्छेत्। लोके पत्यादयो जायादीनां प्रिया भवन्ति कस्मै प्रयोजनाय विचारे क्रियमाणे न पत्यादीनां प्रयोजनाय प्रिया भवन्ति अपितु आत्मनः कामाय एव प्रिया भवन्ति। अतएव तेषु स्वाभिमत्सम्पादकत्वं दशायामिव स्वानिष्टसम्पादकत्वदशायां न प्रीतिरस्ति। अतः तेषां प्रियत्वं सोपाधिकमेव आत्मनस्तु निरुपाधिकं प्रियत्वं। तस्मात् अनात्मभ्यो वैराग्यं प्राप्य यत्र निरुपाधिकं प्रियत्वं तस्यैव आचार्य उपदेशम् अनुश्रवणादिद्वारा तस्यैव साक्षात्कारः इति। स होवाच न वा अरे पत्युः कामाय पतिः प्रियो भवति आत्मनस्तु कामाय पतिः प्रियो भवति न वा अरे जायायै कामाय जाया प्रिया भवति आत्मनस्तु कामाय जाया प्रिया भवति न वा अरे पुत्राणां कामाय पुत्राः प्रिया भवन्ति आत्मनस्तु कामाय पुत्राः प्रिया भवन्ति न वा अरे वित्तस्य कामाय वित्तं प्रियं भवत्यात्मनस्तु कामाय वित्तं प्रियं भवति न वा अरे ब्राह्मणः कामाय ब्रह्मप्रियं भवत्यात्मनस्तु कामाय ब्रह्मप्रियं भवति न वा अरे क्षत्रस्य कामाय क्षत्रं प्रियं भवति आत्मनस्तु कामाय क्षत्रं प्रियं भवति न वा अरे लोकानां कामाय लोकाः प्रिया भवन्ति आत्मनस्तु कामाय लोकाः प्रिया भवन्ति न वा अरे देवानां कामाय देवाः प्रियाः भवन्ति आत्मनस्तु कामाय देवाः प्रियाः भवन्ति न वा अरे भूतानां कामाय भूतानि प्रियाणि भवन्ति आत्मनस्तु कामाय भूतानि प्रियाणि भवन्ति न वा अरे सर्वस्य कामाय सर्वं प्रियं भवति आत्मनस्तु कामाय सर्वं प्रियं भवति आत्मा वारे द्रष्टव्यः श्रोतव्यो मन्तव्यो निधिध्यासितव्यो मैत्रेयी आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितं ततो ब्रह्म तं परात् आद्यो अन्यत्रात्मनो ब्रह्मवेद इत्यादिना ब्रह्म तं पराद्याद्यो अन्यत्रात्मनो ब्रह्मवेद क्षत्रं तं परात् आद्यो अन्यत्रात्मनः क्षत्रं वेद लोकास्तं परात् उर्यो अन्यत्रात्मनो लोकान्वेदं देवास्तं परादुर्यो अन्यत्रात्मनो देवान् वेद भूतानि तं परादुर्यो अन्यत्रात्मनो भूतानि वेद सर्वं तं परात् आद्यो अन्यत्रात्मनः सर्वं वेद इदं ब्रह्मेदं क्षत्रमिमे लोकाः इमे देवाः इमानि भूतानिदं सर्वं यदयम् आत्मा आत्मनि विदिते सर्वं विदितम् इत्युक्तम् आक्षिपति ननु कथम् अन्यस्मिन् विदिते अन्यद् विदितं भवति नैष दोषः न हि आत्मव्यतिरेकेण अन्यत् किञ्चिदस्ति यद्यस्ति न तद्विदितं स्यात् त्वन्यद् अस्ति आत्मैव तु सर्वं तस्मात् सर्वम् आत्मनि विदिते विदितं स्यात् कथं पुनरात्मैव
सर्वम् इत्येतत् श्रावयति ब्रह्म ब्राह्मणजातिः तं पुरुषं पराद् अध्यात् पराकुर्यात् कम यो अन्यत्र आत्मनः आत्मस्वरूप व्यतिरेकेण आत्मैव न भवति यम ब्राह्मणजातिरिति तां यो वेत् तं पराद् अध्यात् सा ब्राह्मणजातिः अनात्मस्वरूपेण मां पश्यतीति। परमात्मा ही सर्वेषामात्मा तथा छत्रं क्षत्रियजातिस्तथा लोकाः देवाः भूतानि सर्वमिदं ब्रह्मेति यानि अनुक्रान्तानि तानि सर्वाणि आत्मैव यदयम् आत्मा यो अयमात्मा द्रष्टव्यः श्रोतव्यः इति प्रकृतः यस्मात् आत्मनो जायतो आत्मन्येव लीयते आत्ममयं च स्थितिकालः आत्मव्यतिरेकेण आग्रहणात् आत्मैव सर्वं ब्रह्म तं परात् आद्यो अन्यत्र आत्मनो ब्रह्मवेदो। अत्र त्रल प्रत्ययः प्रथमार्थे आत्मा अन्यत्वेन दृष्ट्वा ब्राह्मणत्वजातिः अमृतत्व अपादात् निराकर्तव्या अर्थात सर्वस्यापि जगतः आत्मैव तत्त्वं रज्जिरिव सर्पस्य। अत्र अनेक दृष्टान्तोपादानं सामान्य बहुत्व व्यापनाय तदेव विशदयति चिन्मात्रानुगमात् सर्वत्र चित् रूपतैव इत्याह दुन्दुभ्यादि दृष्टान्तैः यस्मिन् गृहीते यद्गृह्यते यस्मिन् गृहीते न गृह्यते तत्तेषु अनुगतं भवतीति न्यायेन जगतो चिदात्ममात्रत्वं निरूपयति। श्रुतिः भगवती स यथा दुन्दुभेः हन्यमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन दुन्दुभ्यघातस्य वा शब्दो गृहीतः। यथा शङ्खस्य धमायमानस्य शब्देन आपूर्यमानस्य न बाह्यान् शब्दान् ग्रहीतुं न शक्नुयात् इति, किन्तु शङ्खधमस्य ग्रहणेन शब्दस्यापि ग्रहणं भवति। स यथा शङ्खस्य धूमायमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय शङ्खस्य तु ग्रहणेन शङ्खधमस्य वा शब्दो गृहीतः। स यथा वीणायै वाद्यमानायै न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय वीणायै तु ग्रहणेन वीणावादस्य वा शब्दो गृहीतः। दुन्दुभि शङ्ख वीणा शब्द सामान्य विशेषणानां यथा शब्दत्वे अन्तर्भावः एवं स्थितिकाले तावत् सामान्य विशेषाव्यतिरेकात् ब्रह्मैकत्वं शक्यम् अवगन्तुं। स यथा आर्द्रैधाग्नेः अभ्याहितात् पृथक् धूमा विनश्चरन्तेव वा अरे अस्य महतो भूतस्य निःश्वसितमेतत् यदृग्वतो यजुर्वेदः सामवेदो अथर्वाङ्गिरसः इतिहासः पुराणं विद्या उपनिषदः यलोकाः सूत्राणि अनुव्याख्यानानि व्याख्याना अन्यस्यैः वैतानि निःश्वसितानि। यथा आर्द्रैधाग्नेः नानाप्रकारकः धूमः निस्सरति। हे मैत्रेयी, एवमेव ऋग्वेदः सामवेदः यजुर्वेदः अथर्ववेदः चतुर्विधं मंत्रजातम् इतिहास इत्युर्वशी पुरुरवसो संवादादि विद्या देवजन विद्या वेदः स्वयम् इत्याद्या उपनिषदः श्लोकाः ब्राह्मण प्रभवा मंत्राः सूत्राणि वस्तुसंग्रह वाक्यानि वेदे यथा आत्मा इत्येव उपासीत् इत्यादीनि मंत्र विवरणानि व्याख्यानानि ते महद्भूत परमात्मनः निश्वास वदस्ति। अर्थात श्वास निश्वासवत् अप्रयत्नोत्थितत्वात् प्रमाणं वेद एव। एकमेव ब्रह्म प्रज्ञानघनम् एकरसं प्रतिपत्तव्यमित्यत आह प्रलय प्रदर्शनाय दृष्टान्तः। स यथा सर्वासामपां समुद्र एकायनमेवं सर्वेषां स्पर्शानां त्वगेकायनमेवं सर्वेषां गन्धानां नासिके एकायनमेवं सर्वेषां रसानां जिह्वैकेकायनमेवं सर्वेषां रूपाणां चक्षुः एकायनमेवं सर्वेषां शब्दानां श्रोत्रम् एकायनमेवं सर्वेषां संकल्पानां मन एकायनमेवं सर्वासां विद्यानां हृदयम् एकायनमेवं सर्वेषां कर्मणां हस्तौ एकायनमेवं सर्वेषाम् आनन्दानाम् उपस्थ एकायनमेवं सर्वेषां विसर्गाणां पायुः एकायनमेवं
सर्वेषाम् अध्वानां पादौ एकायनमेवं सर्वेषां वेदानां वाग् एकायनं यथा सर्वासां नदी वापी तडागादिगतानाम् अपां समुद्र एकप्रलयः एकगमनं सर्वेषां स्पर्शानां मृदु कर्कश कठिन पिक्षिलादीनां वायोः आत्मभूतानां त्वगेकायनम् एवं परम्पराक्रमेण शब्दादौ ग्राहकेण करणेन प्रलीने प्रज्ञानघने उपाध्य भावात् सैन्धवघनवत् प्रज्ञानघनम् एकरस समनन्तं पारं निरन्तरं ब्रह्म व्यवतिष्ठते। तस्मात् आत्मैव एकम् अद्वयमिति प्रतिपत्तव्यं। सर्वेषां गन्धानां पृथ्वीविशेषाणां नासिके घ्राणविषये सामान्यम् इत्यादि मंत्रोक्त सर्वेषां विषयाणां सामान्येषु एव प्रविष्टा न विभाग योग्या भवति। समुद्र इव अविशेषाः तानि च सामान्यानि प्राणमात्रं लीयते। प्राणस्य प्रज्ञानमात्रमेव लीयते। अतः आत्मा एव सर्वेषाम् आश्रयः। सर्वम् आत्मा एवास्ति। स यथा सैन्धवखिल्य उदके प्रास्त उदकमेवानु विलीयते न दाहस्योद्ग्रहणाय इव स्यात्। यतो यतस्तु अददीत लवणमेवैवं वा अर्इदं महद्भूतम् अनन्त अपारं विज्ञानघन एव एतेभ्यो भूतेभ्यः समुत्थाय तानि एवानु विनश्यति न प्रेत्य संज्ञास्तीत्यपरे ब्रवीमिति होवाच याज्ञवल्क्यः। यथा सैन्धवखिल्यः उदके प्रक्षिप्तः उदकमेव विलीयते तज्जलात् पृथक्करणे कोऽपि समर्थः न भवति। यतः उदकं गृहीत्वा स्वादयेत् लवणास्वादमेव तदुदकं न तु खिल्यभावः। तद्वदेव प्रज्ञानघने अनन्ते अपारे निरन्तरे अविद्याजनित भ्रान्तिभेदवर्जिते प्रवेशितः तस्मिन् प्रविष्टे स्वयोनिग्रस्ते खिल्यभावे अविद्याकृते भेदभावे प्राणासिते इदम् एकम् अद्वैतं महद्भूतम् एव अवशिष्यते। देहेन्द्रियभावेन मुक्तः सन् विशेषसंज्ञया विमुच्यते इति होवाच उक्तवान् किल परमार्थदर्शनं भार्यायै याज्ञवल्क्यः। सहोवाच मैत्रेय्य अत्रैव मा भगवान् अमुमुहन् प्रेत्य संज्ञास्तीति सा होवाच न वा अरे अयं मोहं ब्रमीमि अलम वा अर इदं विज्ञानाय। मैत्रेयीवाच शरीरपातानन्तरं तस्य संज्ञा न भवति इत्युक्त्वा भगवन् अमुमुहत्। याज्ञवल्क्यः अरे अहं मोहं न ब्रमीमि। सा परमात्मनः बोधनाय पर्याप्ता। अयमात्मा अविनाशी अतो अलम पर्याप्तं वै। अरे इदं महद्भूतम् अनन्तम् अपारं यथा व्याख्यातं विज्ञानाय विज्ञातुं। शरीरपातानन्तरं कथं तर्हि संज्ञा तस्य संज्ञा नास्ति इत्युच्यते चेत् शृणु। यत्र हि द्वैतमिव भवति तदितर इतरं जिघ्रति तदितर इतरं पश्यति तदितर इतरं शृणोति तदितर इतरं विजानाति। यत्र वा अस्य सर्वम् आत्मैव अभूत् तत्केन कं वदेत् तत्केन कं मन्वीत् तत्केन कं विजानीयात्। येन इदं सर्वं विजानाति तं केन विजानीयात् विज्ञातारम् अरे केन विजानीयादिति। आत्मविज्ञानघनत्वं प्रामाणिकं चेत् तर्हि निषेधवाक्यमपि अयुक्तमिति शङ्कते। कथं तर्हि प्रेत्य संज्ञा नास्ति इत्युच्यते। शृणु। यत्र यस्मिन् अविद्याकल्पिते कार्यकारणसंघातोपाधिजनिते विशेषात्मनि खिल्यभावे हि यस्माद्द्वैतमिव परमार्थतो अद्वैते ब्रह्मणि द्वैतमिव भिन्नमिव वस्तुअन्तरम् आत्मनः उपलक्ष्यते। ननु द्वैतेन उपमीयमानत्वात् अद्वैतस्य परमार्थिकत्वमिति न वाचारम्भणं विकारो नामधेयमिति। श्रुत्यनन्तरात् एकमेव अद्वितीयम् आत्मैवेदं सर्वमिति च। तत्तत्र यस्मात् द्वैतमिव तस्मात् एव इतर असौ परमात्मनः खिल्यभूत। आत्मा अपरमार्थः चन्द्रादेर्यु उदक चन्द्रादि प्रतिबिंब इतरो घ्रातः इतरेण घ्राणेन इतरं घ्रातव्यं जिघ्रति। इतरमिति कारक प्रदर्शनार्थं जिघ्रति।
क्रियाफलयोः अविधानम्। आत्मनि च विज्ञाते सर्वमिदं विज्ञातं भवति। आत्मा इत्येव उपासीत् तदेव सर्वस्मिन् प्राप्तव्यम् अस्ति। आत्मतत्त्वं पुत्रादेरपि प्रेयः, तस्मात् आत्मा द्रष्टव्यः, स च श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति आत्मैवेदं सर्वमिति प्रतिज्ञातस्य हेतुवचनम् आत्मैकसामान्यत्वम् आत्मैक उद्भवत्वम् आत्मैकप्रलयत्वं च। अत्र आत्मनः परमप्रेमास्पदत्वं प्रतिपादितं। ततः इदं सर्वं यदयम् आत्मा इति वाक्येन आत्मविज्ञानेन सर्वविज्ञानं प्रदर्शिते स्थितिकाले सर्वस्यात्मा ग्रहीतुं शक्यमिति प्रतिपादनाय दुन्दुभ्यादि दृष्टान्तत्रयोपादनेन पूर्वोक्तप्रतिज्ञैव समर्थिता। उत्पत्तेः प्रागपि सर्वस्य प्रपञ्चस्य आत्ममात्रत्वमिति प्रतिपादनाय यथा आर्द्र ईन्धन अग्नेः इति दृष्टान्तोपादानेन अयमर्थः समर्थितः। तत्रैव अष्टविधं ब्राह्मणं वेदानाम् अपौरुषेयत्वं तदितर ग्रन्थानां पौरुषेयकृतकत्वेन पौरुषेयत्वं तथानां प्रपञ्चसृष्ट्या रूपप्रपञ्चसृष्टेरपि सङ्ग्रहः। एवम् एकायन प्रक्रिययापि एकमेव ब्रह्म अवगन्तव्यं। तत्रैव यथा सर्वासामपागुं समुद्र एकायनमिति। तत्र विषयस्य प्रलयाभिधानेन विषयसमानजातीयानां कारणानामपि लयं मन्यते। श्रुतिः विषयस्यैव स्वात्मग्राहकत्वेन संस्थानानन्तरं कारणं नाम यथा रूपविशेषस्यैव संस्थानं प्रदीपः करणं सर्वरूपप्रकाशने इति। तस्मात् उत्पत्ति स्थिति लय प्रलय कालेषु प्रज्ञानव्यतिरेकेण अभावात् प्रज्ञानं ब्रह्मैव। आत्मैवेदं सर्वमिति यत् प्रज्ञातं तत् साधितम् इति भवन्तः अधीतवन्तः। अग्रिमे पाठे मुण्डकोपनिषदः परिचयः तथा तृतीयमुण्डकस्य द्वासुपर्णासयुजासखायः इत्यादि मन्त्रद्वयोः व्याख्यानं पठिष्यन्ति।